श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकं 96 भगवद्विभूतयः ज्ञानकर्मभक्तियोगः च। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणाम् अकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयः नागानामस्यनन्तः सुरसरिदपि च श्रोतसां विश्वमूर्ते। ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः भक्तानाम् उद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं। नास्त्यन्तस्त्वद्विभूतेः विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे। धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते। सत्तास्फूर्तिप्रियत्वात्मकमखिल पदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं। ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेद् ज्ञानयोगेऽधिकारः। सक्तानां कर्मयोगः त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसाः भक्तियोगो ह्यमीषाम्। ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशात् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकको नारको वा। आविष्टं मां तु दैवाद् भवजलनिधिपोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुम् अनुगुणवातायितस्तारयेथाः। अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्ते देव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति। दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यः त्वरितमयि भवत्प्रापको वर्धतां मे। ज्ञानायैवातियत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयदि यस्तस्य मुक्तिः कराग्रे। त्वद्ध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्याम्। निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामान् अयि भुवनपते नैव शक्नोमि हातुम्। तद्भूयो निश्चयेन त्वयि निहितमनाः दोषबुद्ध्या भजंस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मङ्क्षुनङ्क्ष्यन्ति सङ्गाः। कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा। चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकारीति उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम्। ऐलप्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन्। त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तद्वदुद्धूतसङ्गं भक्तोत्तंसं क्रियामां पवनपुरपते हन्त मे रुन्धिरोगान्। भक्तोत्तंसं क्रियामां पवनपुरपते हन्त मे रुन्धिरोगान्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।